ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಪ್ರೀತಿಯೋಗ ಹಾಗೂ ಆಯುಷ್ಮಾನ್ ಯೋಗಗಳ ಮಂಗಳವಾರದ ಈ ದಿನ ನಾವು ಅಂಬೆ ಅಂದರೆ ಜಗದಂಬೆಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಕಾಳಿದಾಸರು ಬರೆದಿರುವುದು ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ದುರ್ಗತಿ ನಾಶವಾಗುತ್ತದೆ ದುಃಖಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಮತ್ತು ಮಹಾಭಯಂಕರ ಕಷ್ಟಗಳು ಕೂಡ ದೂರವಾಗುತ್ತವೆ ಜೊತೆಗೆ ಈ ಮಂತ್ರವು ಸೌಭಾಗ್ಯ ವೃದ್ಧಿ ಮಾಡುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಅಭಿವೃದ್ಧಿಯಾಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ರೋಗ ನಿರೋಧಕ ಶಕ್ತಿ ಇರುವವರು ಈ ಒಂದು ಹಣ್ಣನ್ನು ನಿಯಮಿತವಾಗಿ ಸೇವಿಸಿ ಆ ಹಣ್ಣು ಕಿತ್ತಳೆ ಹಣ್ಣು ಕಿತ್ತಳೆ ಹಣ್ಣಿನಲ್ಲಿ ವಿಟಮಿನ್ ಸಿಯ ಪ್ರಮಾಣ ಹೆಚ್ಚಿದೆ ಹಾಗಾಗಿ ಈ ಹಣ್ಣು ರೋಗ ನಿರೋಧಕ ಶಕ್ತಿಯನ್ನು ವೃದ್ಧಿಸುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಅಂಬಿಕಾಯೈ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति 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 श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगता गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघां ध्यायन्त एव जगतां गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघां ध्यायन्त एव जगतां गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति <Sessantik> श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति <Sessantik> श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति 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 श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगता गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघां ध्यायन्त एव जगतां गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघां ध्यायन्त एव जगतां गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघा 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 ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघा ध्यायन्त एव जगतां गुरुवो भवन्ति श्यामाम् घनस्तनतटां शकलीकृताघा ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् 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 शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति श्यामाम् घनस्तनतटाम् शकलीकृताघाम् ध्यायन्त एव जगताम् गुरुवो भवन्ति